ॐ अहं रुद्रेभिर्वसुभिश्चराम्यहमादित्यैरुतविश्वदेवैः अहं मित्रावरुणो भाभिर्म्यहमिन्द्राग्नि अहमश्विनो भा अहं सोमामाहनसं बिभर्म्यहं त्वष्टा आरमुतपूषणं भगम् अहं दाधामिद्रवीणं हविष्माते सुप्राव्ये यजामानाय सुन्वते अहं राष्ट्रे सङ्गमानि वसूनां चिकितुषी प्रथमा यज्ञियानाम् ताम् मा देवा व्याधदुः पुरुत्रा भूरिस्थात्राम् भूर्या पेषयन्ते मया सो अन्नामत्तियो विपश्याति यः प्राणीति य ईं शृणोत्युक्तम् अमन्तवो मान्त उपक्षियन्ति श्रुधिः श्रोतः श्रद्धिवन्ते वदामि अहमेव स्वयमिदम् वादामि जुष्टम् देवेभिरुतमानुषेभिः यम् कामयेतम् तामुग्रम् कृणोमि तम् ब्रह्माणम् तमृषिम् तम् सुमेधाम् अहम् रुद्राय धनुरातानोमि ब्रह्मद्विषेशरावेहन्तवावो अहम् जनाय समदम् कृणोम्यहम् द्यावा पृथिवी आविवेश अहम् सुवे पितरामस्य मूर्धन्मम योनिरप्स्वा अन्तः सामुद्रे ततो वितिष्ठे भुवनानुविश्वोत्तामून्द्याम् वर्ष्मणोपस्पृशामि अहमेव वाता इव प्रवाम्यारभामाणा भुवानानि विश्वा परो दिवा परयेना पृथिव्यै तावाति महिना सम्बाभूव ॐ शान्तिः शान्तिः शान्तिः।